हरिः ओं नमः सर्वेभ्यः। अद्य व्याकरणशास्त्रप्रवेशकक्षायाः 35तमं दिनं। गतपाठमेकवारं दृष्ट्वा वयम् अग्रे चरामः। तत्र प्रगृह्यसंज्ञाविधायकानि सूत्राणि वयं दृष्टवन्तः। तत्र अदसोमात् निपात एकाजना ओत् सम्बुद्धौ शाकल्यस्य एतावनार्षे एवं 4 सूत्राणि वयं दृष्टवन्तः। एकवारं वयं पुनस्मरामः। तत्र ईदुदे द्विवचनं प्रगृह्यम् इति प्रथमं सूत्रं। यत्र द्विवचनेषु रूपेषु ईकारः वा ऊकारः वा एकारः वा अन्ते भवति, तादृशं रूपं प्रगृह्यसंज्ञकं भवति इति दृष्टवन्तः। तत्र ईदन्तम् उदन्तम् एदन्तम् इति स्वीकरणीयम्। तत्र उदाहरणं हरि मति इति ईदन्तस्य उदाहरणं, तथा ऊदन्तस्य गुरु साधु इति भवति। पुनः एदन्तस्य सीते वने एवं उदाहरणानि भवन्ति। तथा क्रियापदेषु अपि भवति इति दृष्टं। तत्र वन्देते पचेते गम्येते एवं आत्मनेपदेषु तत्र लट्लक द्विवचनरूपमपि तत्र भवति इति दृष्टं। ततः परं तत्र प्रगृह्यसंज्ञा अस्ति इति कारणेन तत्र सन्धिः न भवति। अस्तु, अनन्तरम् अदसोमात् इति दृष्टवन्तः। तत्र अधशब्दस्य यत्किमपि रूपं भवति यत्र मात् परे ईकारः वा ऊकारः वा एकारः वा दृश्यते चेत् तत्रापि प्रगृह्यसंज्ञा भवति इति दृष्टं। तत्र उदाहरणम् अदसो इत्यत्र अधशब्दस्य उदाहरणं वयम् अमु अमि एवं पुंलिङ्गे द्विवचनरूपं तथा बहुवचनरूपमपि दृष्टवन्तः। तथा पुनः स्त्रीलिङ्गे अमु इति द्विवचनान्तं रूपं, पुनः नपुंसकलिङ्गे अमु इति द्विवचनान्तं रूपम्, एवं 4 रूपाणि तत्र भवन्ति इति दृष्टवन्तः। पुनः मात् परे अस्ति इति कारणेन क्वचित् यत्र अकच्छति प्रत्ययः भवति चेत् तत्र यद्यपि तत्र ईदन्तम् उदन्तम् एदन्तं भवति चेदपि तत्र प्रगृह्यसंज्ञा न भवति, तेन तत्र सन्धिकार्यं प्रवर्तते इति ज्ञातम्। पुनः निपात एकजनाङ् इत्यत्रापि यत्र यस्मिन् निपाते एकः एव अच्वर्णः भवति तादृशः निपातः प्रगृह्यसंज्ञकः भवति इति दृष्टवन्तः। तत्र अनाङ् विहाय आङ् इति आङ् निपातं विहाय अन्येषु यत्र यत्र एकः एव अच्वर्णः भवति तत्र सर्वत्र प्रगृह्यसंज्ञा भवति, तेन तत्र सन्धिकार्यं न भवति इति दृष्टवन्तः। अत्र उदाहरणमिति चेत् तत्र आ आ इ एवं यत्र सम्भाषणवेलायां वयं यत् तत्र प्रयुज्यते तत्सर्वं तत्र गृह्यते। अतः निपातसंज्ञया तत्र प्रगृह्यसंज्ञा भवति। पुनः अणाङ् इत्यनेन यत्र आङ् प्रयोगः भवति तत्र निपातसंज्ञा अवश्यं भवति, परन्तु तत्र प्रगृह्यसंज्ञा न भवति, तेन तत्र सन्धिकार्यमपि भवति। उदाहरणम् आगच्छत् इति तत्र उदाहरणम्। अत्र आगच्छत् इत्यत्र तत्र आङ् इति उपसर्गः तत्र भवति, अतः तत्रापि तत्र प्रगृह्यसंज्ञा न भवति, तत्र सन्धिकार्यं भवति इति दृष्टवन्तः। अत्र उदाहरणम् इ इन्द्रः उ उमेशः एवम् उदाहरणानि वयं दृष्टवन्तः। पुनः आङ् विधाने पुनः एकवारं स्मारयितुमिच्छामि। तत्र अणाङ् इत्यनेन आङ् विहाय अन्यत्र सर्वत्र इति दृष्टं। तत्र आङ् इत्यस्य दृश्यरूपम् इति पश्यामः चेत् तत्र आङ् इत्यत्र ङकारस्य संज्ञा भवति, तेन केवल आकारः एव अवशिष्यते। अत्र आ इत्येव श्रूयते सर्वदा। परन्तु तत्र आ इति निपात अन्यः अपि एकः निपातः तत्र वर्तते। तत्र आ इ वयं पूर्वं दृष्टवन्तः खलु, तत्रापि आ इति वर्तते, परन्तु सः आकारः भिन्नः। आङ् इत्यस्मात् उत्पद्यमानः आकारः भिन्नः। अतः यद्यपि उभयोः अपि दृश्यरूपम् आ इति अस्ति, तथापि
मूलरूपे क्वचित् आकारः एव भवति, क्वचित् आङ् इति भवति, ङकारस्य संज्ञा भवति। इदानीं केवल आकारः एव यत्र मूलरूपे भवति तत्र उदाहरणम् इमे भवन्ति। यथा तत्र वाक्यस्मरणयोः तत्र केवल आकारस्य प्रयोगः भवति। आ एवं नु मन्यसे तथा आ एवं किल तत् इत्यत्र आ इति भवति, तत्र आङ् नास्ति। अतः आ एव अस्ति इति कारणेन तत्र प्रगृह्य संज्ञा भवति। तेन तत्र सन्धिनिषेधः इत्युक्ते प्रकृतिभावः अपि तत्र भवति इति ज्ञातव्यं। परन्तु यत्र आङ् इति भवति तत्र आङ् यत्र भवति तत्र अवश्यं सन्धिकार्यं भवति। किमर्थम्? अत्र अणाङ् इत्यनेन तत्र प्रगृह्य संज्ञा न भवति, तेन तत्र सन्धिकार्यम् अवश्यं भवति। तत्र पुनः आङ् इत्यस्य अर्थः कः इति पृच्छामः चेत् तत्र त्रयः अर्थाः भवन्ति। एकः अर्थः अत्र अर्थः न एकत्र धातोः उपसर्गरूपेण तत्र तस्य प्रयोगः भवति, यथा आगच्छति इतिवत् सः एकः प्रयोगः। अन्यत्र द्वित्रापि प्रयोगः दृश्यते, यथा इत्युक्ते ईषत् इत्यर्थे तथा मर्यादा अभिविद्यार्थे अपि आङ् प्रयोगः भवति। अत्र पूर्वम् अस्माभिः दृष्टं यत्र आङ् इति उपसर्गस्य उदाहरणं पूर्वं वयं दृष्टवन्तः। इदानीं वयम् अन्यानि उदाहरणानि पश्यामः। तत्र ईषदर्थे अपि आङ् प्रयोगः भवति। तेन ईषद् उष्णम् इत्यस्मिन् अर्थे आङ् प्लस् उष्ण इति शब्दप्रयोग स्थितिः। तत्र पुनः आङ् इत्यस्य निपातसंज्ञा न भवति, तेन क्षम्यतां प्रगृह्य संज्ञा न भवति, तेन सन्धिः भवति। एवम् ओष्ण इति रूपं भवति। ओष्णं नाम ईषदुष्णम् इति अर्थः। तद्वत् एव मर्यादा अर्थे तथा अभिविद्यार्थे अपि भवति इति वयं दृष्टवन्तः। अत्र अद्रेः अत्र पर्वतात् इति अर्थः। पर्वतपर्यन्तम् इत्युक्ते पर्वतं मर्यादा अर्थे पर्वतं विहाय इति अर्थः। अभिविद्यार्थे पर्वतेन सह इति अर्थः। अतः आद्रेः इत्यनेन मर्यादार्थे पर्वतं विहाय अन्यत् सर्वम् इति अर्थः। यदि अभिविद्यार्थः स्वीक्रियते तत्र पर्वतेन सह सर्वम् इति अर्थः। एवं तत्र त्रिषु अर्थेषु अपि आङ् प्रयोगः भवति। अन्यत्र आङ् इति उपसर्गरूपेण अपि भवति। एवं चतुर्षु स्थलेषु अपि आङ् इति प्रयोगः भवति। तत्र सर्वत्र अपि प्रगृह्य संज्ञा न भवति, तेन तत्र सन्धिकार्यं भवति इति ज्ञातव्यम्। अस्तु, इदानीम् अग्रे चरामः। अग्रे ओत् इति अपरं सूत्रं वयं दृष्टवन्तः। अत्र ओकारान्त यदि निपातः ओकारान्तः भवति, सः निपातः अपि प्रगृह्य संज्ञकः भवति इति ज्ञातव्यम्। अतः ओ, अहो, हो, आहो, उताहो, नो, अथो, अथो इत्येव। किमर्थमिति चेत् तत्र एकाचितेन यत्र यत्र यस्मिन् निपाते एकः एव अच्वर्णः अस्ति तत्र प्रगृह्य संज्ञा निपात एकाचनाङ् इत्यनेन भवति। परन्तु तत्र अहो, हो इति पश्यामः चेत् तत्र अनेकवर्णाः सन्ति इति कारणेन तत्र पृथक् सूत्रम् अवतारितं। पुनः तत्र अहो ईशा इति उदाहरणं। पुनः तत्र सम्बुद्धो शाकल्यस्येतावनर्षे इत्यत्र यत्र सम्बोधनारूपम् इति शब्दे परे भवति लोकप्रयोगेषु तत्र विकल्पेन तत्र प्रगृह्य संज्ञा भवति इति दृष्टवन्तः। तत्र उदाहरणं धेनो इति। अत्र धेनो इति सम्बोधनारूपं, तथा परम् इति शब्दः वर्तते। अतः तत्र विकल्पेन प्रगृह्य संज्ञा भवति। यदि प्रगृह्य संज्ञा भवति तेन तत्र प्रकृतिभावः अपि भवति। अतः धेनो इति रूपं। यदि प्रगृह्य संज्ञा न भवति तदानीम् अवादेशः भवति, धेनविति इति रूपं। पुनः तत्र क्वचित् वकारस्य लोपः भवति, तेन धेन इति अत्र नकारः स्यात्, धेन इति भवति। पुनः विष्णु इति उदाहरणं। तत्रापि विष्णु इति प्रगृह्य पक्षे
अप्रगृह्य पक्षे विष्णविति इति अवादेशे कृते विष्णविति रूपं पुनः वकारलोपे विष्णे इति रूपम् एतानि वयं गतकक्षायां वयं दृष्टवन्तः मूलपाठमपि वयं पठितवन्तः अद्य वयम् अवशिष्टानि सूत्राणि पठितुम् आरभामहे तत्र इको सवर्णे शाकल्यस्य ह्रस्वश्च ऋत्यकः पुनः मय उयो ओव त्रीणि सूत्राणि पठितुं प्रयत्नं कुर्मः ततः परम् अचोरहाभ्यां द्वे अह एवं सूत्रद्वयम् अवशिष्टं स्यात् अग्रे अस्तु इदानीम् आरभामहे तत्र प्रथमं सूत्रं मय उयो ओव इति सूत्रं तत्र चत्वारि पदानि सन्ति मयः उयः वः वा पुनः ngमोरस्वादचि ngमण्नित्यम् इत्यस्मात् अचि इति अनुवर्तते अत्र अधिकारत्रयम् अनुवर्तते तत्र संहितायां पदस्य पूर्वत्रासिद्धम् एतत् विधिसूत्रं वर्तते इदानीं सूत्रार्थं पश्यामः तत्र मयः मै इति प्रत्याहारः तत्र ञकारं विहाय सर्वाणि वर्गीयानि व्यञ्जनानि तत्र भवन्ति आहत्य 24 वर्णाः तत्र भवन्ति पुनः उयः इति निपातः अयं निपातः अत्र छादिगणे भवति अत्र छादयो सत्त्वे इत्यत्र निपातसंज्ञा भवति अत्र उयः इत्यस्य छादयो सत्त्वे इत्यनेन निपातसंज्ञा भवति अत्र उयि इत्येव रूपम् अत्र उयः इति यद्यपि अत्र सूत्रे अस्ति उयि इत्येव रूपं तत्र पुनः ञकारस्य इत्संज्ञा भवति तेन उ इत्येव दृश्यरूपं भवति अतः उयि इति निपातः मूलरूपम् उयि इति भवति परन्तु तत्र दृश्यरूपं तु उ इत्येव भवति पुनः वः इत्यत्र इति वकारः इति अर्थः पुनः वा इत्युक्ते विकल्पेन इति अर्थः कः अर्थः यत्र उयि निपातः मै वर्णात् परं भवति तत्र उयि इत्यस्य वकारादेशः भवति विकल्पेन इत्येवं तत्र अर्थः स्वीकरणीयः इत्युक्ते यत्र यत्र उ इति निपातः मूलरूपम् उयि इति भवति यत्र उ निपातः मै वर्णात् परं भवति तदानीं उकारस्य वकारादेशः भवति इति अर्थः अत्र उदाहरणं किम् उक्तम् अत्र उदाहरणमेवं दृश्यते अत्र एकं स्मर्तव्यं उयि इत्येतत्तु निपातः वर्तते परन्तु उयि इत्यत्र एकः एव अच्वर्णः अस्ति इति कारणेन निपात एकजनाङ् इत्यनेन तत्र निपातसंज्ञा प्रगृह्यसंज्ञा भवति तेन तत्र सन्धिकार्यं निषिध्यते अतः उ उक्तम् इत्यत्र सन्धिकार्यं नैव भवति उ उक्तम् इत्यत्र सन्धिकार्यं नैव भवति किमर्थं तत्र उ इत्यस्य प्रगृह्यसंज्ञा पूर्वमेव अस्माभिः प्राप्ता निपात एकजनाङ् इत्यनेन अतः उ उक्तम् इत्यत्र सन्धिकार्यं नैव भवति इदानीम् अत्र किम् उच्यते मै वर्णात् परं यत्र उ निपातः भवति तत्र उ निपातस्य वकारादेशः अतः अत्र मकारः मै वर्णः अस्ति यतः ञकारं विहाय सर्वाणि व्यञ्जनानि खलु अतः सर्वाणि वर्गीयव्यञ्जनानि अतः मकारः वर्गीयव्यञ्जनं परन्तु ञकारः नास्ति अतः मै वर्णः भवति मकारः अतः मकारात् परम् उकारः अस्ति अतः उकारस्य वकारादेशः भवति तेन किं वकारः उक्तम् इत्येवं भवति पुनः किम् उक्तम् इति भवति अपरस्मिन् पक्षे तत्र यदि वकारादेशः न भवति विकल्पेन भवति इति उक्तम् अतः वकारादेशः यत्र न भवति तत्र उकारः एव भवति किमु उक्तम् इति रूपम् अतः किम् उक्तं किमु उक्तम् एवं रूपद्वयं तत्र भवति तत्र एकमेव उदाहरणं परन्तु तत्र शास्त्रीयचर्चा भवति परन्तु इदानीम् अस्मिन् स्तरे न आवश्यकम् इति मत्वा वयम् अग्रे चरामः मम प्रश्नः अस्ति
Angasya Trivida, I wrote the last two, Ish Dushaname or Adre. So which one was the first one? No, Adre itself there are two meanings, Maryada Artha and Abhiviti Artha. It's not I thought there were three different types. So No. I forgot. Adre itself it's an example for both Maryada and Abhiviti. Oh, okay. Then except this again the Upasarga form like Agachati is another example. Total 4 you can take. अस्तु धन्यवादः. अस्तु धन्यवादः. वयम् अग्रिमकक्षायां मिलिष्यामः.